श्रीराम उवाच पांच भौतिक देहस्य चोत्पत्तिर्विलय स्थितिः स्वरूपं च कथं देव भगवन् वक्तुमर्हसि। श्री भगवानुवाच पंचभूतैः समारब्धो देहोऽयं पांचभौतिकः तत्र प्रधानं पृथिवी शेषाणां सहकारिता जरायुजोऽण्डजश्चैव स्वेदजश्चोद्भिजस्तथा एवं चतुर्विधः प्रोक्तो देहोऽयं पांचभौतिकः मानसस्तु परः प्रोक्तो देवानामेव सस्मृतः तत्र वक्ष्ये प्रथमतः प्रधानत्वाज्जरायुजं शुक्रशोणितसम्भूता वृत्तिरेव जरायुजः स्त्रीणां गर्भाशये शुक्रमृतुकाले विषेद्यदा योषितो रजसा युक्तं तदेव स्याज्जरायुजं बाहुल्याद्रजसस्त्री स्याच्छुक्राधिक्ये पुमान् भवेत् शुक्रशोणितयोः साम्ये जायते च नपुंसकः ऋतुस्नाता भवेन्नारी चतुर्थे दिवसे ततः ऋतुकालस्तु निर्दिष्ट आषोडशदिनावधि तत्र युग्मदिने स्त्री स्यात् पुमान् युग्मदिने भवेत् षोडशे दिवसे गर्भो जायते यदि सुभ्रुवः चक्रवर्ती भवेद्राजा जायते नात्र संशयः ऋतुस्नाता यस्य पुंसः साकाङ्क्षं मुखमीक्षते तदा कृतिर्भवेद्गर्भस्तत्पश्येत् स्वामिनो मुखम् यास्ति चर्मावृतिः सूक्ष्मा जरायुः सा निगद्यते शुक्रशोणितयोर्योगस्तस्मिन्नेव भवेद्यतः तत्र गर्भो भवेद्यस्मात्तेन प्रोक्तो जरायुजः अण्डजाः पक्षिसर्पाद्याः स्वेदजा मशकादयः उद्भिज्जास्तृणगुल्माद्या मानसाश्च सुदर्शयः जन्मकर्मवशादेव निषिक्तं स्मरमन्दिरे शुक्रं रजःसमायुक्तं प्रथमे मासि तद्रवम् कललं बुद्बुदं तस्मात्ततः पेशी भवेदिदं पेशीघनं द्वितीये तु मासि पिण्डः प्रजायते कराङ्घ्रिशीर्षकादीनि तृतीये सम्भवन्ति हि अभिव्यक्तिश्च जीवस्य चतुर्थे मासि जायते ततश्चलति गर्भोऽपि जनन्या जठरे स्वतः पुत्रश्चेद्दक्षिणे पार्श्वे कन्या वामे च तिष्ठति नपुंसकस्तूदरस्य भागे तिष्ठति मध्यतः अतो दक्षिणपार्श्वे तु शेते माता पुमान् यदि अङ्गप्रत्यङ्गभागाश्च सूक्ष्माः स्युर्युगपत्तदा विहाय श्मश्रुदन्तादीन् जन्मानन्तरसम्भवान् चतुर्थे व्यक्ततां तेषां भावानामपि जायते पुंसां स्थैर्यादयो भावा भीरुत्वाद्यास्तु योषितां नपुंसके च ते मिश्रा भवन्ति रघुनन्दन मातृजं चास्य हृदयं द्विषयानभिकाङ्क्षति ततो मातुर्मनोभीष्टं कुर्याद्गर्भविवृद्धये ताञ्च द्विहृदयां नारी माहुर्दौहृदिनीं ततः अदानाद्दौहृदानां स्युर्गर्भस्य व्यङ्गतादयः मातुर्यद्विषये लोभस्तदार्तो जायते सुतः प्रबुद्धं पञ्चमे चित्तं मांसशोणितपुष्टता षष्ठे स्थिस्नायुनखरकेशलोमविविक्तता बलवर्णौ चोपचितौ सप्तमे त्वङ्गपूर्णता पादान्तरितहस्ताभ्यां श्रोत्ररन्ध्रे पिधायसः उद्विग्नो गर्भसंवासादस्ति गर्भलयान्वितः आविर्भूतप्रबोधोऽसौ गर्भदुःखादिसंयुतः हा कष्टमिति निर्विण्णः स्वात्मानं शोषुचत्यथ अनुभूता महासह्याः पुरा मर्मच्छिदो सकृत् करम्भवालुकास्तप्ता दह्यन्ते च सुखाशयाः जठरानलसन्तप्ताः पित्ताख्यरसविप्रुषः गर्भाशये निमग्नं तु दहन्त्यतिभृशं तु माम्
औदर्यक्रिमिवक्राणि कूटशाल्मलिकण्टकैः तुल्यानि चतुदन्त्यार्तं पार्श्वास्थिक्रकचार्दितं गर्भे दुर्गन्धभूयिष्ठे जठराग्निप्रदीपिते दुःखं मयाप्तं यत्तस्मात् कनीयः कुम्भपाकजम् पूयासृक्ष्लेष्मपायित्वं वान्ताशित्वं च यद्भवेत् अशुचौ कृमिभावश्च तत्प्राप्तं गर्भशायिना गर्भशय्यां समारुह्य दुःखं यादृक्मयापि तत् नातिशेते महादुःखं निःशेषं नरकेषु तत् एवं स्मरन् पुरा प्राप्ता नानाजातीश्च यातनाः मोक्षोपायमपि ध्यायन् वर्ततेभ्यः स तत्परः अष्टमे त्वक्श्रुतिः स्यातामोजस्तेजश्च हृद्भवं शुद्धमापीतरक्तञ्च निमित्तं जीवितं मतं मातरं च पुनर्गर्भं चञ्चलं तत्प्रधावति ततो जातोष्टमे गर्भो न जीवत्योजसोज्झितः किञ्चित्कालमवस्थानं संस्कारात् पीडिताङ्गवत् समयः प्रसवस्य स्यान्मासेषु नवमादिषु मातुरस्रवः नाडीमाश्रित्यान्ववतारिता नाभिस्थनाडी गर्भस्य मात्राहाररसावहा तेन जीवति गर्भोऽपि मात्राहारेण पोषितः अस्थियन्त्रविनिष्पष्टः पतितः कुक्षिवर्त्मना मेदोसृग्दिग्धसर्वाङ्गो जरायुपुटसंवृतः निष्क्रामन्भृशदुःखार्तो रुदन्नुच्चैरधोमुखः यन्त्रादेव विनिर्मुक्तः पतत्युत्तानशाय्यधः अकिञ्चित्कृत्तथा बालो मांसपेशी समास्थितः श्वमार्जारादिदंष्ट्रिभ्यो रक्ष्यते दण्डपाणिभिः पितृभद्राक्षसं वेत्ति मातृवड्डाकिनीमपि यूयं वयं वो वदति दीर्घकष्टं तु शैशवं श्लेष्मणापि हिता नाडी सुषुम्ना यावदेव हि व्यक्तवर्णं च वदनं तावद्वक्तुं न शक्यते अत एव च गर्भेऽपि रोदितुं नैव शक्यते दृप्तोऽथ यौवनं प्राप्य मन्मथज्वरविह्वलः गायत्यकस्मादुच्चैस्तु तथा कस्माच्च वल्गति आरोहति तरून् वेगाच्छान्तानुद्वेजयत्यपि कामक्रोधमदान्धः सन्नकाश्चिदपि वीक्षते अस्थिमांसशिरालाया वामाया मन्मथालये उत्तानभूतमण्डूकपाटितोदरसन्निभे आसक्तस्मरबाणार्त आत्मना दह्यते भृशम् अस्थिमांसशिरात्वभ्यः किमन्यद्वर्तते वपुः वामानां मायया मूढो न किञ्चिद्वीक्षते जगत् निर्गते प्राणपवने देहो हन्त मृगीदृशः वृथा हि जायते नैव वीक्ष्यते पञ्चशैर्दिनैः महापरिभवस्थानं जरां प्राप्याति दुःखितः श्लेष्मणापि हितो रस्को जग्धमन्नं न जीर्यते सन्नदन्तो मन्ददृष्टिः कटुतिक्तकषाय भुक् वातभुग्नकटिग्रीवः करो रुचरणोल्बणः गदायुतसमाविष्टः परित्यक्तस्वबन्धुभिः निःशौचो मलदिग्धाङ्ग आलिङ्गितवरोषितः ध्यायन्न सुलभान् भोगान् केवलं वर्तते चलः सर्वेन्द्रियक्रियालोपाद्धस्यते बालकैरपि ततो मृतिजदुःखस्य दृष्टान्तो नोपलभ्यते यस्माद्बिभ्यन्ति भूतानि प्राप्तान्यपि परामृजम् नीयते मृत्युना जन्तुः परिष्वक्तोऽपि बन्धुभिः सागरान्तर्जलगतो गरुडेनैव पन्नगः हाकान्ते हाधनं पुत्राः क्रन्दमानः सुदारुणं मण्डूक इव सर्पेण मृत्युना नीयते नरः मर्मसूत्कृष्यमाणेषु मुच्यमानेषु सन्धिषु यद्दुःखं म्रियमाणस्य स्मर्यतां तन्मुमुक्षुभिः दृष्टा वा क्षिप्यमाणायां संज्ञया ह्रियमाणया
मृत्युपाशेन बद्धस्यत्राता नैवोपलभ्यते संरुध्यमानस्तमसा महच्चित्तमिवाविशन् उपाहूतस्तदाज्ञातीनीक्षते दीनचक्षुषा अयस्पाशेन कालेन स्नेहपाशेन बन्धुभिः आत्मानं कृष्यमाणं तं वीक्षते परितस्तथा हिक्कया बाध्यमानस्य श्वासेन परिशुष्यतः मृत्युना कृष्यमाणस्य नखल्वस्तिपरायणम् संसारयन्त्रमारूढो यमदूतैरधिष्ठितः त्वयास्यामीति दुःखार्तः कालपाशेन योजितः किं करोमि क्व गच्छामि किं कृष्णामि त्यजामि किम् इति कर्तव्यतामूढः कृच्छ्राद्देहात्यजत्यसून् यातनादेहसम्बद्धो यमदूतैरधिष्ठितः इतो गत्वानुभवति यायास्तायमयातनाः तासु यल्लभते दुःखं तद्वक्तुं क्षमते कुतः कर्पूरचन्दनाद्यैस्तु लिप्यते सततं हि यत् भूषणैर्भूष्यते चित्रैः सुवस्त्रैः परिधार्यते अस्पृश्यं जायते प्रेक्ष्यं जीवत्यक्तं सदा वपुः निष्कासयन्ति निलयात् क्षणं न स्थापयन्त्यपि दह्यते च ततः काष्ठैस्तद्भस्म क्रियते क्षणात् भक्ष्यते वा श्रृगालैश्च गृध्रकुक्कुटवायसैः पुनर्न दृश्यते सोऽपि जन्मकोटिशतैरपि माता पिता गुरुजनस्वजनो ममेति मायोपमे जगति कस्य भवेत् प्रतिज्ञा एको यतो व्रजति कर्म पुरःसरोऽयं विश्रामवृक्षसदृशः खलु जीवलोकः सायं सायं वासवृक्षं समेताः प्रातः प्रातस्तेन तेन प्रयान्ति त्यक्त्वान्योन्यं तञ्च वृक्षं विहङ्गा यद्वत्तद्वज्ज्ञातयोज्ञातयश्च मृतिबीजं भवेज्जन्म जन्मबीजं भवेन्मृतिः घटयन्त्रवदश्रान्तो बम्भ्रमीत्यनिशं नरः गर्भे पुंसः शुक्रपाताद्यदुक्तं मरणावधि तदेतस्य महाव्याधेर्मत्तो नान्योऽस्ति भेषजम् इति श्रीपद्मपुराणे उपरिभागे शिवगीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे शिवराघवसंवादे पिण्डोत्पत्तिकथनं नाम अष्टमोऽध्यायः।